सात्वतां पतिः देवो विनयता साक्षी मुकुन्दो मितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिस्योऽन्तकः अजो महर्स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मातिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदनीपतिः त्रिविधक्रीडसाध्यक्षो महाशृङ्गकृतान्तकृत् महावराहो गोविन्दः सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तचक्रगदाधरः वेदात्साङ्गो जितकृष्णो दुरसङ्कर्षणो अच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनः भगवान् भगवानन्दी वनमाली अनायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा कण्डपरशु दारुणो दविनप्रदः दिविषु सर्वदृव्यासो वाचस्पतिरयोनिजः सुसामा सामगत्सामा निर्वाणं भेषजं विषक्।